श्रीमद्रामायणे वाल्मीकीये आदिकाव्ये उत्तरकाण्डे 370तमः सर्गः। मृतबालकार्थे द्विजविलापः। प्रस्थाप्य तु स शत्रुघ्नं भ्रातृभ्यां सह राघवः प्रमुमोद सुखी राज्यं धर्मेण परिपालयन्। ततः कतिपयाहस्सु वृद्धो जानपदो द्विजः मृतं बालम् उपादाय राजद्वारम् उपागमत्। रुदन् बहुविधा वाचः स्नेहदुःखसमन्विताः असकृत् पुत्रपुत्रेति वाक्यमेतदुवाचः। किं नु मे दुष्कृतं कर्म पुरा देहान्तरे कृतं यदहं पुत्रमेकं त्वां पश्यामि निधनं गतम्। अप्राप्तयौवनं बालं पञ्चवर्षसहस्रकम् अकाले कालमापन्नं मम दुःखाय पुत्रका। अल्पैरहोभिर्निधनं गमिष्यामि न संशयः अहं च जननी चैव तव शोकेन पुत्रका। न स्मराम्यनृतं ह्युक्तं न च हिंसां स्मराम्यहं सर्वेषां प्राणिनां पापं कृतं नैव स्मराम्यहम्। केनाद्य दुष्कृतेनायं बाल एव ममात्मजः अकृत्वा पितृकार्याणि गतो वैवस्वतक्षयम्। नेदृशं दृष्टपूर्वं मे श्रुतं वा घोरदर्शनं मृत्युः अप्राप्तकालानां रामस्य विषये यथा। रामस्य दुष्कृतं किञ्चित् महदस्ति न संशयः यथा हि विषयस्थानां बालानां मृत्युरागतः। न ह्यन्यविषयस्थानां बालानां मृत्युतो भयं त्वं राजन् जीवयस्त्वैनं बालं मृत्युवशं गतम्। राजद्वारिमरिष्यामि पत्न्या सार्धम् अनाथवत् ब्रह्महत्यां ततो राम समुपेत्य सुखी भव। भ्रातृभिः सहितो राजन् दीर्घमायुरवाप्स्यसि उषिताः स्म सुखं राज्ये तवास्मिन् सुमहाबला। इदं तु पतितं ह्यस्मात् तव रामवशे स्थिताः कालस्य वशमापन्नाः स्वल्पं हि नः सुखम्। सम्प्रत्यनाथो विषयः इक्ष्वाकूणां महात्मनां रामं नाथं इहासाद्य बालान्तकरणं ध्रुवम्। राजदोषैर्विपद्यन्ते प्रजा ह्यविधिपालिताः असद्वृत्ते तु नृपतौ अकाले म्रियते जनः। यद्वा पुरेष्वयुक्तानि जना जनपदेषु च कुर्वते न च रक्षास्ति
तदा कालकृतं भयम् सुव्यक्तं राजदोषो हि भविष्यति न संशयः पुरे जनपदे चापि ततो बालवधो ह्ययम् एवं बहुविधैर्वाक्यैः उपरुध्य मुहुर्मुहुः राजानं दुःखसन्तप्तः सुतं तम् उपगूहते इति आर्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये उत्तरकाण्डे 370तमः सर्गः।